Welcome to learning the Bhagavad Gita, Chapter 1, Dhyan Vandan. Om Partaya Pratibodhitam Bhagavata Narayana Naswayam Vyasena Gatita Purana Munina Madhye Mahabharatam Advaitamrutavarshiniം Bhagavatim Ashtadasādhyayini Mamba Tvam Anusandadami Bhagavad Gite Bhave Dvaishinam Yam Brahma Varunendra Rudra Maruta Stunvanti Divestave Vedai Sanghapada Kramopanishadai Gayantiyam Samagaha Dhyanavastitadadgatena manasa Pashyantiyam yogino Yashantana vidu suragana Devaya tasmai namaha. Bhagavad Gita, Chapter 1, Verse number 1. Dhritarashtra Uvacha Dharma Kshetre Kurukshetre Dharma Kshetre Kurukshetre Samaveta Yuyutsavaha Samaveta Yuyutsavaha Dharma Kshetre Kurukshetre Samaveta Yuyutsavaha Dharma Kshetre Kurukshetre Samaveta Yuyutsavaha Mamakaha Pandavaschaiva Mamakaha Pandavaschaiva Kima Kurvat Sanjaya Kima Kurvat Sanjaya Mamakaha Pandavaschaiva Kima Kurvat Sanjaya Dharma Kshetre Kurukshetre Samaveta Yuyutsavaha Mamakaha Pandavaschaiva Kima Kurvat Sanjaya Dharma Kshetre Kurukshetre Samaveta Yuyutsavaha Mamakaha Pandavaschaiva Kima Kurvat Sanjaya. Verse number 2. Sanjay Uvacha Dristva tu Pandavanikam Dristva tu Pandavanikam Vyudam Duryodhanastada Vyudam Duryodhanastada Dristva tu Pandavanikam Vyudam Duryodhanastada Dristva tu Pandavanikam Vyudam Duryodhanastada Dristva tu Pandavanikam Vyudam Duryodhanastada Acharyam upasangamya Acharyam upasangamya Raja Vachana Mabravit Raja Vachana Mabravit Acharyam upasangamya Raja Vachana Mabravit Acharyam upasangamya Raja Vachana Mabravit Acharyam upasangamya Raja Vachana Mabravit Drishtva tu Pandavanikam Vyudam Duryodhanastada Acharyam upasangamya Raja Vachana Mabravit
दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। Verse number 3. पश्येतां पाण्डुपुत्राणाम् आचार्य महतिं च मुम् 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 व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता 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 पश्येतां पाण्डुपुत्राणाम् आचार्य महतिं च मुम् व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता पश्येतां पाण्डुपुत्राणाम् आचार्य महतिं च मुम् व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता पश्येतां पाण्डुपुत्राणाम् आचार्य महतिं च मुम् व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता। Verse number 4. अत्र शूरा महेश्वासा भीमार्जुन समायुधि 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 युयुधानो विराटश्च द्रुपदश्च महारथः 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 अत्र शूरा महेश्वासा भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः अत्र शूरा महेश्वासा भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः अत्र शूरा महेश्वासा भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः। Verse number 5. धृष्टकेतुश्चेकितानः
धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् काशीराजश्च वीर्यवान् काशीराजश्च वीर्यवान् धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः शैब्यश्च नरपुङ्गवः पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः. Verse number 6. युधामन्युश्च विक्रांत युधामन्युश्च विक्रांत उत्तमौजाश्च वीर्यवान् उत्तमौजाश्च वीर्यवान् युधामन्युश्च विक्रांत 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 उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः सर्व एव महारथाः सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः युधामन्युश्च विक्रांत उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः युधामन्युश्च विक्रांत उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः युधामन्युश्च विक्रांत उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः. Verse number 7. अस्माकं तु विशिष्टाये अस्माकं तु विशिष्टाये तन्निबोध द्विजोत्तम तन्निबोध द्विजोत्तम अस्माकं तु विशिष्टाये तन्निबोध द्विजोत्तम अस्माकं तु विशिष्टाये तन्निबोध द्विजोत्तम अस्माकं तु विशिष्टाये तन्निबोध द्विजोत्तम
अस्माकं तु विशिष्टाय तन्निबोध द्विजोत्तम नायका मम सैन्यस्य नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते संज्ञार्थं तान् ब्रवीमि ते नायका मम सैन्यस्य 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 संज्ञार्थं तान् ब्रवीमि ते अस्माकं तु विशिष्टाय तन्निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते अस्माकं तु विशिष्टाय तन्निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते अस्माकं तु विशिष्टाय तन्निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते टेक्स्ट नंबर 8 भवान् भीष्मश्च कर्णश्च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः कृपश्च समितिञ्जयः भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च सौमदत्तिस्तथैव च अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च वर्स नंबर 9 अन्ये च बहवः शूरा अन्ये च बहवः शूरा मदर्ते त्यक्तजीविताः मदर्ते त्यक्तजीविताः अन्ये च बहवः शूरा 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 मदर्ते त्यक्तजीविताः नानाशस्त्र प्रहरणाः नानाशस्त्र प्रहरणाः सर्वे युद्ध विशारदाः सर्वे युद्ध विशारदाः नानाशस्त्र प्रहरणाः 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 सर्वे युद्ध विशारदाः अन्ये च बहवः शूरा
मदर्ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अन्ये च बहवः शूरा मदर्ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अन्ये च बहवः शूरा मदर्ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः. Verse number 10. अपर्याप्तं तदस्माकम् अपर्याप्तं तदस्माकम् बलं भीष्माभिरक्षितम् बलं भीष्माभिरक्षितम् अपर्याप्तं तदस्माकम् बलं भीष्माभिरक्षितम् अपर्याप्तं तदस्माकम् बलं भीष्माभिरक्षितम् अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं त्विदमेतेषाम् पर्याप्तं त्विदमेतेषाम् बलं भीमाभिरक्षितम् बलं भीमाभिरक्षितम् पर्याप्तं त्विदमेतेषाम् बलं भीमाभिरक्षितम् पर्याप्तं त्विदमेतेषाम् बलं भीमाभिरक्षितम् पर्याप्तं त्विदमेतेषाम् बलं भीमाभिरक्षितम् पर्याप्तं त्विदमेतेषाम् बलं भीमाभिरक्षितम् अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्. Verse number 11. अयनेषु च सर्वेषु यथा भागमवस्थिताः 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 भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि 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 अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि अयनेषु च सर्वेषु यथा भागम् अवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि. Verse number 12. तस्य संजनयन् हर्षम् कुरुवृद्धः पितामहः
तस्य संजय नयन हर्षम कुरु वृद्धः पितामहः। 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 सिंहनादं विनद्यौचै। सिंहनादं विनद्यौचै। शंखं दद्मौ प्रतापवान। शंखं दद्मौ प्रतापवान। सिंहनादं विनद्यौचै। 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 शंखं दद्मौ प्रतापवान। तस्य संजय नयन हर्षम कुरु वृद्धः पितामहः। सिंहनादं विनद्यौचै। शंखं दद्मौ प्रतापवान। तस्य संजय नयन हर्षम कुरु वृद्धः पितामहः। सिंहनादं विनद्यौचै। शंखं दद्मौ प्रतापवान। तस्य संजय नयन हर्षम कुरु वृद्धः पितामहः। सिंहनादं विनद्यौचै। शंखं दद्मौ प्रतापवान। वर्ष नंबर 13। ततः शंकाश्च वैर्यश्च। ततः शंकाश्च वैर्यश्च पणवानक गोमुखाः। पणवानक गोमुखाः। ततः शंकाश्च वैर्यश्च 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 पणवानक गोमुखाः। सहस्रैवाभ्यहन्यन्त। सहस्रैवाभ्यहन्यन्त। सशब्दस्तुमलोऽभवत्। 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 सहस्रैवाभ्यहन्यन्त। सशब्दस्तुमलोऽभवत्। सहस्रैवाभ्यहन्यन्त। सशब्दस्तुमलोऽभवत्। सहस्रैवाभ्यहन्यन्त। सशब्दस्तुमलोऽभवत्। सहस्रैवाभ्यहन्यन्त। सशब्दस्तुमलोऽभवत्। ततः शंकाश्च वैर्यश्च पणवानक गोमुखाः। सहस्रैवाभ्यहन्यन्त। सशब्दस्तुमलोऽभवत्। ततः शंकाश्च वैर्यश्च पणवानक गोमुखाः। सहस्रैवाभ्यहन्यन्त। सशब्दस्तुमलोऽभवत्। ततः शंकाश्च वैर्यश्च पणवानक गोमुखाः। सहस्रैवाभ्यहन्यन्त। सशब्दस्तुमलोऽभवत्। वर्ष नंबर 14। ततः श्वेतैर्हयैर्युक्ते ततः श्वेतैर्महैर्युक्ते महती स्यन्दने स्थितौ। महती स्यन्दने स्थितौ। ततः श्वेतैर्हयैर्युक्ते महती स्यन्दने स्थितौ। ततः श्वेतैर्हयैर्युक्ते महती स्यन्दने स्थितौ। ततः श्वेतैर्हयैर्युक्ते महती स्यन्दने स्थितौ। माधवः पाण्डवश्चैव। माधवः पाण्डवश्चैव दिव्यो शंको प्रदत्मतुः। दिव्यो शंको प्रदत्मतुः। माधवः पाण्डवश्चैव दिव्यो शंखौ प्रदत्मतुः। माधवः पाण्डवश्चैव
दिव्यो शङ्को प्रदत्मतुः माधवः पाण्डवश्चैव दिव्यो शङ्को प्रदत्मतुः ततः श्वेते हययुक्ते महति चन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यो शङ्को प्रदत्मतुः ततः श्वेते हययुक्ते महति चन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यो शङ्को प्रदत्मतुः